नमो व्रातवर्ये नमो गणवर्ये नमः प्रमथवर्ये नमः स्यास्तुलम्बोदराय क्रन्दाय विघ्नविनाशिने शबदाय श्रीवरदमूर्तये नमो नमः स्वाहा। ओम लं नमस्ते गणपतये मेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि मेव केवलं धर्तासि तमेव केवलं हर्तासि मेव सर्वं खल्विदं ब्रह्मासि साक्षादात्मासि नित्यं स्वाहा। अहं वच्मि सत्यं वच्मि स्वाहा। अवक्तम् अवक्तारमो अवश्रोतारम् अवदातारमो अवधातारम् अवानोदानमवशिष्यम् अवश्चात्तात् अवरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवोद्भात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् स्वाहा। वाङ्मयस्थो जन्मजः आनन्दमयस्त्वं ब्रह्ममयः सच्चिदानन्दाद्वितीयोऽसि प्रत्यक्षं ब्रह्मासि ज्ञानमयो विज्ञानमयोऽसि स्वाहा। सर्वज्ञकृतं तत्त्वो जायते सर्वज्ञकृतं तत्त्वतिष्ठते सर्वज्ञकृतं तैलयमेष्यते सर्वज्ञकृतं त्वयप्रत्येते भूमिरापोनलोनिलोन सन्नश्चेधवाभुरस्सनिजङ्गतिः याते हेतुर्मेढस्त्वमहस्ते बभोवदे धनुः यास्मान् विश्वरस्त्वमयक्ष्मया परिभुजा नमस्ते अस्मादिदायानादुदाय धृष्णवे भाभ्यामुदते नमो बाहुभ्यां तव धन्मने धन्वनो हेतिरस्मान् ऋणक्तु विश्वतः भोय इषुधिस्तवारे अस्मन्निधेहितो नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्यदिशान्यवरये नमो नमो वृक्षेभ्यो पशूनाम्बरये नमो नमः सस्मिन्नराय तुहीमदेवदीनाम्बरये नमो नमः बभ्रुषाय दिव्याधनेन्नानाम्बरये नमो नमः हरिकेशायोपवीजने पुष्णानाम्बरये नमो नमः नमस्य हेत्रे जगदाम्बरये नमो नमो रुद्रायादामिने क्षेत्राणाम्बरये नमो नमः सूताय हन्याय वरानाम्बरये नमो नमो रोहिताय स्थवरये वृक्षाणाम्बरये नमो नमो मन्त्रणे वाणिजाय कक्षाणाम्बरये नमो नमो भवतये वारिवस्तुदाय औषधीनाम्बरये नमो नमो उच्चेद्घोषाय कृतयनेवत्तीनाम्बरये नमो नमः कृत्सवीताय धावते सम्मराम्बरये नमः। सेनानाम्बरये नमो नमो निजज्ञिनै सुधिमदेवस्वराणाम्बरये नमो नमो मङ्गले परिवत्सरे स्थायोनाम्बरये नमो नमो निजैरवे परिजनायारण्याणाम्बरये
महेश्वर सुमपूजितमन्दस्मितवदना जय देव जय देव जय देव जय श्री गुरुदत्त हर श्री गुरुदत्त हारतिनि गुणवीरा आश्रित वन्दरा जय देव అమ్మా నడువు నడవండి మీరు నడవండి తీసుకున్నావు కదా అమ్మా నడువు